नारायणायेति पञ्चाक्षराणि नारायणायेति पञ्चाक्षराणि एतद्वै नारायण एतद्वै नारायण स्याष्टाक्षरं पदं स्याष्टाक्षरं पदं एतद्वै नारायण स्याष्टाक्षरं पदं एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायण यो ह वै नारायण स्याष्टाक्षरं पदमध्येति स्याष्टाक्षरं पदमध्येति यो ह वै नारायणस्याष्टाक्षरं पदमध्येति यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपप्रवस्सर्वमायुरेति अनपप्रवस्सर्वमायुरेति विन्दते प्राजापत्यगं विन्दते प्राजापत्यगं रायस्पोषङ्गौपत्यं रायस्पोषङ्गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति ततोऽमृतत्वमश्नुत इति य एवं वेद य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपं प्रणवस्वरूपम् अकार उकारमकार इति अकार उकारमकार इति तानेकधा समभरत्त तानेकधा समभरत्त भरत्तदेतदोमिति भरत्तदेतदोमिति समभरत्तदेतदोमिति तानेकधा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् जन्मसंसारबन्धनात् यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति ॐ नमो नारायणायेति मन्त्रोपासकः मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति वैकुण्ठभुवनलोकं गमिष्यति तदिदं परं पुण्डरीकं तदिदं परं पुण्डरीकं विज्ञानघनं विज्ञानघनं तदिदं परं पुण्डरीकं विज्ञानघनं तदिदं परं पुण्डरीकं विज्ञानघनं तस्मात् तदिदावन्मात्रं तस्मात् तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकन्नारायणं सर्वभूतस्थमेकन्नारायणं कारणरूपमकारपरब्रह्मों कारणरूपमकारपरब्रह्मों एतदथर्वशिरो यो धीते एतदथर्वशिरो यो धीते प्रातरधीयानो प्रातरधीयानो रात्रिकृतं पापन्नाशयति रात्रिकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायमधीयानो सायमधीयानो दिवसकृतं पापन्नाशयति दिवसकृतं पापन्नाशयति सायमधीयानो दिवसकृतं पापन्नाशयति सायमधीयानो दिवसकृतं पापन्नाशयति माध्यन्दिनमादि माध्यन्दिनमादि त्याभिमुखोधि त्याभिमुखोधीयानः त्याभिमुखोधीयानः
माध्यन्दिनमादित्याभि मुखोधीयानः मुखोधीयानः पञ्चपातकोप पातकात्प्रमुच्यते पञ्चपातकोपपातकात्प्रमुच्यते माध्यन्दिनमादित्याभिमुखोधीयानः पञ्चपातकोपपातकात्प्रमुच्यते माध्यन्दिनमादित्याभिमुखोधीयानः पञ्चपातकोपपातकात्प्रमुच्यते सर्ववेदपारायणपुण्यल्लभते नारायणसायुज्यमवाप्नोति नारायणसायुज्यमवाप्नोति य एवं वेद इत्युपनिषत् सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्मिषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीकृष्णार्पणमस्तु।